पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं वन्दे संस्कृतमातरम् सर्वेभ्यः मम नमस्कारः। बहु दिनेभ्यः परं एषः वर्गः भवति। वयं तद्गीतप्रकरणे स्मः। अवशिष्टं दृष्ट्वा वयं पुस्तकं स्वीकुर्मः। अत्र तद्गीतप्रत्ययानां विषये वयं पठितवन्तः। अत्र इञ् प्रत्ययः, अण् प्रत्ययः, मतु प्रत्ययः इति बहूनां विषये वयं ज्ञानं प्राप्तवन्तः। इदानीम् अग्रे गच्छामः। एतद् पी डि एफ़् अपि वयं दृष्टवन्तः। एतत् अवशिष्टं वयं पश्यामः। अण् प्रत्ययः तेन रक्तं रागात् पाणिनि सूत्रमस्ति। अतः अण् प्रत्ययः अतः वर्णविषये अपि तस्य उपयोगः भवति। अनन्तरं तृतीयसमर्थेन इति अस्ति इति कारणात् तृतीयसमन्तात् समर्थात् सुबन्तात् रक्तं वर्णः इति अर्थे अण् प्रत्ययः भवति। उदाहरणार्थं कषाय प्लस् अण् काषाय भवति। बहु परिचितपदं काषाय वस्त्रम्। काषाय कथम् आगतम् इत्युक्ते कषाय प्लस् अण्, अतः पुनः एतत् कथं सिद्धिः भवति इति वयं दृष्टवन्तः। अण् इति कारणात् कण्णित् अतः आदिवृद्धिः काषाय। अस्तु, काषाय वस्त्रम् अथवा काषायं वस्त्रं, काषायं वस्त्रं पृथक् पदद्वयं भवति, काषाय वस्त्रं समस्तपदं भवति। अनन्तरं तेन प्रोक्तं, तेन उक्तं, प्रोक्तम् इति उक्तम्। अत्र तद्विधप्रत्ययः छ भवति। छ स्थाने इ आदेशः। इदानीं पाणिनिना प्रोक्तम्, अत्र पाणिनि प्लस् च, तेन प्रोक्तम् इति कारणात् अत्र च प्रत्ययः भवति। पाणिनिसूत्रमस्ति, पाणिनि प्लस् च स्थाने इय, अतः पाणिनीय। अनन्तरं पाणिनीयं व्याकरणं, पाणिनीयं पाणिनीयप्रातिपदिकं भवति, पाणिनीयं पदम्। संज्ञायाम् अण् प्रत्ययः, मक्षिकाभिः कृतं माक्षिकं, माक्षिकम् इत्युक्ते मधु, मक्षिकाभिः कृतं माक्षिकं, संज्ञा संज्ञा। चरति अत्रापि तद्विधप्रत्ययः भवति। चरति इत्यस्मिन् अर्थे तृतीयसमर्थात् टक् प्रत्ययः भवति। चरति इति चर् धातोः लट् लकारस्य प्रथमपुरुष एकवचनं। तत्र पश्यतु, चरति एक क्रियापदं, सामान्यतया नामपदानि एव भवन्ति। अत्र क्रियापदस्य प्रयोगः अस्ति पाणिनीयसूत्रे बहु विरलतया। अत्र चरति इत्यस्य अस्मिन् सूत्रे द्वौ अर्थौ स्वीक्रियते। चर् धेनुः चरति इत्युक्ते भक्षति इति अर्थे भवति। अतः चर् गमनक्रियापि चर्, अनन्तरं भक्षणक्रियापि चर्।
द्वयोः अपि अर्थयोः सर्वेभ्यः प्रातिपदिकेभ्यः वर्तमानसूत्रे तक् प्रत्ययः विधीयते। अतः चरति गच्छति इति अर्थे भवतु अथवा चरति खादति इति अर्थे भवतु डक् प्रत्ययः भवति। डक् इत्युक्ते तने इक आदेशः, थक् इक आदेशः। गद्रा चरति धादिकः, चरति अत्र भक्षति इति अर्थे। दधि प्लस् तक् दधि प्लस् इक दादिक दादिकं दादिकं मिष्टान्नं दध्ना कृतं मिष्टान्नं दादिकं मिष्टान्नं। शकटेन चरति च यत्र गमनक्रिया इत्युक्ते शकट प्लस् टक् टक् स्थाने एक आदेशः। शाकटिक शाकटिकः ग्रामवासी, शकटेन गच्छति इति कारणात् शाकटिकः ग्रामवासी। हस्तिना चरति, हस्ति इत्युक्ते गजः, सः हास्तिकः। अस्तिन् प्रातिपदिकं प्लस् तक् इक आदेशः। कित्ति इति कारणात् आदिवृद्धिः भवति। अत्र तद्धितप्रत्यये नित् ङित् कित् आदिवृद्धिं कारयन्ति। हास्तिन् हास्तिक प्रातिपदिकं हास्तिकः। हास्तिकः आरक्षकः वनं रक्षति। योजनं गच्छति, योजनं किञ्चित् दूरं गच्छति अस्मिन् अर्थे। द्वितीयसमर्थात् अत्र योजनं द्वितीयविभक्तिमध्ये अस्ति इति कारणात् द्वितीयसमर्थात् योजनशब्दात् ठञ् प्रत्ययः भवति। योजन एक दूरस्य एकम् आपणं सप्त किलोमीटर्। योजनं यावत् यः गच्छति तस्य निर्देशं कर्तुं योजनशब्दात् तञ् प्रत्ययः भवति। योजनं गच्छति सः यौजनिकः, स तावदेव दूरं भ्रमणार्थं सः एकं योजनं गच्छति चिन्तयतु, सः यौजनिकः। योजन प्लस् तञ् यौजनिक प्रातिपदिकं यौजनिकः। योजनशतं गच्छति सः यौजनशतिकः, बहु सामर्थ्यमस्ति तस्य अथवा बलमस्ति। अतः शतयोजनं गच्छति इत्युक्ते यौजनशतिकः। योजनशत ठञ् ठञ् स्थाने एकादेशः, सर्वं वयम् अत्र पठितुं शक्नुमः। संस्कृतं तत्रापि तद्धितप्रत्ययः भवति, टक् प्रत्ययः भवति। तृतीयासमर्थात् समर्थात् संस्कृतम् अस्मिन् अर्थे टक् प्रत्ययः, सम्यक् कृतं संस्कृतं, कल्चर्ड् प्रासेस् रिफैन्। अत्र टक् प्रत्ययः इत्युक्ते इक आदेशः। दध्ना संस्कृतं दादिकम्, मूलरूपस्य अपेक्षया दध्ना यस्य उत्कर्षः कृतः अस्ति तद् दादिकं। दादिकम् अपूपं पैर्वडै, दादिकम् अपूपं। दधि प्रष्टक् सर्वं वयं पठितुं शक्नुमः। दादिकः मरीचैः, मरीचिः ब्लाक् संस्कृतं मारीचिकम्, मारीचिकं। टक् किन्तु इति कारणात् अत्र आदिवृद्धिः भवति। मारीचिकम् अपूपम् आञ्जनेयस्य प्रिय खाद्यं मिळगुवडै। मरीचिकटक् मारीचिक प्रातिपदिकं मारीचिकः। अत्र मन्ये एकः प्रत्ययः अस्ति यञ्ज्, बहिस् यञ्ज्, यञ्ज् ङित् अनन्तरं
इति इति कारणात् यकारस्य लोपः भवति अनन्तरं यत् इति कारणात् आदिवृत्तिः बहिस् बाक्य बाक्य बाक्यः बहि अस्ति इति बाक्यः ईकक् इति एकः प्रत्ययः बहिस् ईकक् ईकक् मध्ये ईक इक् इति इति कारणात् लोपः भवति बहिस् ईक बहिस् ईकक् कित् प्रत्यय इति कारणात् आदिवृत्तिः बहिस् ईक अनन्तरं बाहीक बाहीकः अन्येकः प्रत्ययः यत् गो यत् गव् अत्र आदेशः अस्ति गोस्थाने गव् आदेशः गोस्थाने अव् आदेशः गव् गव्य गव्यं बहुपचितं गव्यम् अनन्तरम् अन्येकः प्रत्ययः मयट् प्रत्ययः गो प्लस् मयट् गोमय इष्टि इति इति कारणात् लोपः मय गोमय गोमयम् अनन्तरम् अन्येकः प्रत्ययः त्यप् ये सर्वम् अस्माकं पुस्तके नास्ति वयं जानीमः अव्यया त्यप् अव्ययं भवति त्यप् इहत्य इहत्य इहत्यः इह अव्ययः अस्ति तद् अव्ययं न भवति इह एकः अव्ययः तस्मात् त्यप् प्रत्ययः योजनीयः इहत्यः अत्रत्यः इहत्यः तत्र प्लस् त्य तत्रत्यः इह तत्र सर्वम् अव्ययम् अव्ययात् परे त्यप् प्रत्ययः योजनीयः योजयामः चेत् ईर्षात्येव तत्रत्यः इहत् अत्रत्यः इहत्यः अनन्तरं ठञ्ज् कालाट् ठञ्ज् मास ठञ्ज् तदेव मासिक मासिकः मासिकं मासिकं मासिकपरिचितपदं तद् मास परे ठञ्ज् प्रत्ययः भवति चेत् पुनः ठक् प्रत्ययः ठक् स्थाने इक वयं पूर्वं दृष्टवन्तः वर्ष प्लस् ठक् वार्षिक वार्षिकोत्सवं वार्षिकं सर्वम् इदानीं परिचितपदं किन्तु तद्धितं पदं तद् कथं तत्र कीदृश तद्धितप्रत्ययः भवति इति ज्ञानम् इदानीं वयं प्राप्तवन्तः अन् नक्षत्रेण युक्तः कालः नक्षत्रवाचिनः तृतीया समर्थात् अत्र नक्षत्रेण इति तृतीया अस्ति इति कारणात् तृतीया समर्थात् युक्तः कालः अस्मिन् अर्थे अन् तद्धितप्रत्ययः विधीयते पुष्येण युक्तः मासः पौषः मासः पुष्येण अण् अनन्तरं तदेव नित् इति कारणात् किं भवति तत्र आदिवृद्धिः भवति तद् पौष पौषः भवति सर्वम् आवश्यकं पौषः भवति अवधेयं केचन अन्य तद्धितप्रत्ययाः सन्ति तरप् तमप् इयसुन् इष्टं च ये सर्वं वयं पूर्वमेव पठितवन्तः अनन्तरं मट्ट् डट् तमट् इत्यादयः पूर्णप्रत्ययाः तदपि वयं पठितवन्तः आर्डिनल् नम्बर्स् एतत् सर्वम् अत्र न योजिताः कारणं पूर्वं पठितवन्तः इति कारणात् किन्तु इदानीं वयं जानीमः तरप् तमप् इष्टनीयसुन् सर्वं तद्धितप्रत्ययाः तादृशमेव मट्ट् डट् तमट् पूर्णान्तप्रत्ययाः अपि तद्धितप्रत्ययाः उपरि निर्दिष्टाः तद्धितप्रत्ययाः पूर्वमेव पाठिताः इति कारणात् अस्मिन् लेखे न योजिताः अनन्तरम् अत्र आदेशविषये वयं पठितवन्तः इदानीं संक्षेपरूपेण अत्र लिखितमस्ति फ आयन आदेशः ध ये आदेशः ख ईन आदेशः छ इय आदेशः घ इय आदेशः यत्र घ प्रत्ययः भवति तत्र इय आदेशः भवति
च प्रत्यय भवति ई आदेशः भवति ख प्रत्यय भवति ईन आदेशः भवति ट प्रत्यय भवति ए आदेशः भवति प प्रत्यय भवति आयन आदेशः भवति अत्र वयं बहु अधिकं पठितवन्तः अस्तु इदानीं वयं पुस्तकं स्वीकुर्मः पुस्तकं स्वीकृत्य किञ्चित् पठामः पुटसंख्या 184 तद्धितप्रत्ययः नवदश पाठसंख्या नवदश अस्तु तद्धितप्रत्ययानां विषये एकः लेखः अस्ति कथा अस्ति वयं पठामः अत्र स्थूल अक्षरैः मुद्रितानि पदानि तद्धितान्तपदानि एतां कथां सावधानं पठत विन्ध्यपर्वते कस्मिंश्चित् वृक्षे किञ्चन शौकं शुकानां समूहः बहवः शुकाः सन्ति तत्र शौकम् आसीत् तत्र कश्चित् शुकः पत्न्या सह न्यवसत् ताभ्यां दम्पतिभ्यां शावकौ प्राप्तौ द्वयं शावकौ प्राप्तौ एकदा कश्चित् व्याधः जालं प्रसार्य तौ शावकौ गृहीतवान् शावक चिन्नकुटि एकं शावकं कस्मैचित् साधवे विक्रीतवान् साधुः स्वीकृतवान् विक्रीतवान् अपरं कश्चित् सौनिकः इत्युक्ते मुच्च सूना प्राणिवधस्थानं प्रयोजनं यस्य सः सौनिके तद्धितपदमिति कारणात् तत्र विग्रहवाक्यं लिखितमस्ति किन्तु सौनिकः इत्युक्ते बुच्चर् इति वयम् अवगच्छामः चेत् पर्याप्तं क्रीतवान् तौ उभौ क्रेतारौ शावकं स्वं गृहं नीत्वा तम् आलापयन्तौ आहारं च खादयन्तौ प्रेम्णा पालितवन्तौ आलापयन्तौ इत्युक्ते आलापनं सुखेन सह भाषणं कान्वर्सेशन् कृतवन्तौ अत्र सुखद्वयमिति कारणात् दीयते साधुः अत्र एकः सुखः साधोः गृहे वसति अन्यः सौनिकस्य गृहे वसति वातावरणं भिन्नम् साधुः शावकस्य नाम राम इति अकरोत् सौनिकः शुकस्य नाम दुर्मुखः इति नामधेयं कृतवान् सौनिकस्तु दुर्मुखः इति दुर्मुखः शुकस्य नाम साधोः गृहे प्रवृद्धः रामः तस्य मधुरैवचनैः दिने दिने संस्कृतः अभवत् उत्तमरीत्या तस्य वर्धनं जातं संस्कृतः अभवत् सः आगतान् जनान् सुवचनैः प्रीणयन् सात्विकं भावं प्रकटयति सात्विकं भावम् इत्युक्ते सत्त्वस्य सम्बन्धिनः साधुः वैयाकरणः आसीत् सः शिष्यान् व्याकरणं पाठयति अत्र वैयाकरणः तद्धितपदं तदीयं पाठं श्रुत्वा तस्य पाठं श्रुत्वा
वैयाकरणस्य पाठं श्रुत्वा रामः मम नाम रामः परन्तु नाहं दाशरथिः अहं रामः इति दशरथस्य अपत्यं न अहं मम नाम राम अतः जानकी जनकस्य अपत्यं स्त्री जानकी सौमित्रिः सौमित्रि इत्युक्ते लक्ष्मणः सुमित्रायाः अपत्यं पुमान् अनन्तरम् आञ्जनेयः अञ्जनायाः अपत्यं पुमान् वा नास्ति मत्सकाशे मम समीपे लक्ष्मणः नास्ति आञ्जनेयः नास्ति कारणम् अहं दशरथस्य पुत्रः रामः नास्मि सर्वम् अस्माकं तद्धितपदानां परिचयार्थम् अत्र कथा अस्ति लिखितमस्ति अनन्तरं मत्सकाशे इत्यादीनि वाक्यानि वदन् जनानां मनः रञ्जयति स्म कः रामः तत्र दुर्मुखः दुर्मुखः तु अन्य सौनिकस्य गृहे वसति किल सः किं करोति परुषवचनानि श्रुत्वा परुषकठोर वचनानि श्रुत्वा श्रुत्वा दिने दिने अतीव दुष्टः अभवत् तदा तदा असौ मया हतः शत्रुः अनिष्ये च अपरानपि इति दुर्वचनानि वदन्ति वदति सः ईश्वरो अहम् अहं भोगी भोगः अस्य अस्ति इति भोगी पुल्लिङ्गपदम् सिद्धोऽहं बलवान् बलम् अस्य अस्ति सुखी इत्यादिवचनैः दौष्ट्यं दर्शयति दुष्टभावं दर्शयति स्म कदाचित् तौ शावकौ पञ्जरबन्धनात् पञ्जर पञ्जरबन्धनात् कथञ्चित् मुक्तिं प्राप्तवन्तौ योजनदूरे किञ्चित् दूरे आम्रतरौ रामः नीडं विरच्य सुखेन न्यवसत् आम्रवृक्ष नीडं चित्ते कूडु तरुः आम्रतरौ आम्रवृक्षे अपरस्मिन् न्यग्रोधपादपे दुर्मुखो न्यवसत् दुर्मुखः अन्यशुकः सः न्यग्रोध पादपे न्यग्रोधवृक्षः इत्युक्ते बेनियन् ट्री तत्र एकदा कश्चित् पथिकः पन्थमार्गं गच्छति पन्थानं गच्छति इति पथिकः ट्रावलर् तेनैव मार्गेण आगतः न्यग्रोधपादपस्य छायायां विश्रमितुं कामम् आतपक्लान्तं तं दृष्ट्वा दुर्मुखः अन्यान् पक्षिणः उद्दिश्य अये मानवः मनोः अपत्यं पुमान् मानवः कश्चित् आगतः तस्य चक्षुषी अपनयत चक्षुद्वयम् अपनयत गलं भित्त्वा अश्नाम अश्नाम इत्युक्ते खादतु गलं भित्त्वा सौनिकस्य गृहे वासः किल तादृशमेव वदतु गलं भित्त्वा अश्नाम इति उच्चैः अक्रोशत् तत् श्रुत्वा पथिकः पलायत धावनं कृतवान् ततः सः आम्रतरोः समीपम् आगतः तदा रामशुकः इतरान् विहङ्गान् प्रावदत् विहङ्गान् प्रावदत् अवदत् अये कोऽपि अतिथिः आगतः अस्ति तस्य आतिथ्यं करवाम अद्यं पाद्यं च कल्पयाम पाद्यम् इत्युक्ते
जलम पादौ सर्वं पयामः तद् पात्रं मुनिजनाः आगच्छन्ति गुरवः आगच्छन्ति चेत् तद् तेषां कृते अद्यम् अद्यं पाद्यं सर्वं अस्माकं संस्कृतिः. विस्मितः पथिकः चिन्तयत् अये तत्रत्य शुकः तथा वदति कठोर वचनैः भाषणं करोति अत्रत्य तु एवं वदति किमत्र कारणं स्यात् इति तेन पृष्टः रामः अवदत् आवां यमलौ भ्रातरौ यमलौ ट्विन्स् भ्रातरौ अहं साधोः गृहे प्रवृद्धो अभवम् तत्र सर्वदा अतिथीन् उपचरन्तं साधुम् अपश्यम् मधुर आलापान् अशृणवम् कान्वर्सेशन् मधुर आलापान् अशृणवम् अथो मे बुद्धिः एवं प्रवर्तते. सः शुकः सौनिकस्य गृहे न्यवदत्त अजानि मेषानि सूकरांश सूकरांश हन्यमानान् अपश्यत् परुषवचनानि च अशृणोत् ततः तस्य बुद्धिः तादृशी इति. अत एव उच्यते सत्सङ्गतिः आवश्यकी आहारशुद्धौ सत्त्वशुद्धिः इति च. एकः श्लोकः अस्ति युक्त आहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्न अवबोधस्य योगो भवति दुःखः. सर्वं युक्तः भवति चेत् अत्र योगः भवति दुःखः दुःखं न भवति दुःखहानिः भवति. एतस्यां कथायां स्थूलाक्षरैः मुद्रितानि पदानि तद्धितप्रत्ययान्तानि सन्ति. आवरणे पदस्य विग्रहवाक्यं दर्शितम् अस्ति. अस्तु, अत्र कथा समाप्ता. वयम् अत्र स्थगयामः. सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्. ॐ शान्ति शान्ति शान्तिः.